स्वांगंधर्वाय घनस्वामिन्द्रस्वाम बृहस्पतिः त्वामोखदे सोमो राजाविद्वान्यचवादमुच्यता चन्द्रं लेपनं समर्पयामि श्रीशदे लक्ष्मीशपत्न्या बहोरात्रे भास्वेन छत्राणि रूपमस्विनौ व्यात्तम् हिरण्यखाडा मुम्बई खाडा सर्वलोकं मयि खाडा ओम इदग्गुं हविः प्रजननं म्यायस्तु दशभिरग्गुं सर्वगडग्गुं स्वस्ताये आत्मसनि प्रजास ओम द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो न अवयं कुरु सञ्जः कुरु प्रजाभ्यो भयन्दः वसुभ्यः शिवानि देव सवितभूतानि पराशुभं निरुद्रं कन्दयासु